ஸ்ரீ குருபியோ நமக அனைவருக்கும் நமஸ்காரம் இன்று சனிக்கிழமை நரசிம்மருக்கு உகந்த வளர்ப்பிரை திதி இணைந்துள்ளது இந்த நாம் ஸ்ரீ புராணத்தில் ஸ்ரீ நரசிம்மரை போற்றி சனி பகவான் சனீஸ்வர பாராயணம் செய்யலாம் யார் ஒருவர் இந்த நரசிம்மஸ்துதியை குறிப்பாக சனிக்கிழமை என்றும் சனிப்பெயர்ச்சியிலும் பக்தியுடன் பாராயணம் செய்கிறார்களோ அவர்களை ஒருபோதும் நான் தொந்தரவு செய்ய மாட்டேன் சனி பகவானின் எதிர்மறையான அம்சங்களிலிருந்து அவர்கள் என்று சனி தேவனை நரசிம்மருக்கு வாக்கு கொடுத்துள்ளதாக இந்த இந்த ஸ்தோத்திரத்தில் சொல்பவர்களது அனைத்து தடைகளும் துன்பங்களும் அவர்களது விருப்பங்கள் நிறைவேறும் ஸ்தோத்திரத்தோட பலசுதி சொல்றது நம்ம ஸ்தோத்திரத்தை பார்க்கலாம் ஸ்ரீ கிருத்தம் ஸ்ரீ கிருஷ்ண சுலபோ பக்தி யுக்தானு अनन्यगतिकाणां च प्रभुर्भक्तैकवत्सलः शनैश्चरस्तत्र नृसिंहदेवस्तुतिं चकारामलचित्तवृत्तिः प्रणम्य साष्टाङ्गमशेषलोककिरीटनीराजितपादपद्मं श्रीशनिरुवाच यत्पादपङ्कजरजः परमादरेण संसेवितं सकलकल्मषराशिनाशं कल्याणकारकमशेषनिजानुगानां सत्वं नृसिंहमयि देहि कृपावलोकम् सर्वत्र चञ्चलतया स्थितया हि लक्ष्म्या ब्रह्मादिवन्द्यपदया स्थिर पादारविन्दयुगलं परमादरेण सत्त्वं नृसिंहमयि देहि कृपावलोकम् यद्रूपमागमशिरः प्रतिपाद्यमाद्यम् आध्यात्मिकादिपरितापहरम् विचिन्त्यम् योगीश्वरैरपगता किल दोषसङ्गैः सत्त्वं नृसिंहमयि देहि कृपावलोकम् प्रह्लादभक्तव च साहरिविरासीत् स्तम्भे हिरण्यकशिपुं य उदारभावः पूर्वो निदाय उदरं न करैर्ददार सत्त्वं नृसिंहमयि देहि कृपावलोकं यो सरीसृपेभ्यः सर्वात्मकः परमकारुणिकोरक्ष सत्त्वं न सिंहमयि देहि कृपावलोकम् यन्निर्विकारपररूपविचिन्तनेन योगीश्वराविषयवीतसमस्तरागाः विश्रान्तिमा समस्तरागाः पराज्ञां स सत्वं नृसिंहायि देहि कृपावलोकं यद्रूपमुग्रमरिमर्दनभावशाली सञ्चिन्तनेन सकला भवभीतिहारी भूतज्वरग्रहसमुद्भवभीतिनाशम् सत्त्वं नरसिंहमयि देहि कृपावलोकम् यस्योत्तमम् यश उमापतिमग्रजन्म शक्रादिदैवतसभासु समस्तगीतं श्रुत्वैक सर्वशमलप्रशमेकदक्षम् सत्त्वं नृसिंहमयि देहि कृपावलोकम् श्रीकृष्ण उवाच इत्थं श्रुत्वा स्तुतिं देवः शणिना कल्पितां हरिः उवाच ब्रह्मवृन्दस्तं शणिं तं भक्तवत्सलक श्रीनृसिंह उवाच प्रसन्नोऽहं शणे तुभ्यं वरं वरयशोभनं यं वाञ्चसि तमेव त्वं सर्वलोकहितावहं श्रीशणिरुवाच नृसिंहत्वं मयि कृपां कुरु देव मद्वासरस्तव प्रीतिकरस्या देवतापते मत्कृतं त्वत्परं स्तोत्रं शृण्वन्ति च पठन्ति च सर्वान् कामान् पूरयेताः तेषां त्वं लोकभावन श्रीनृसिंह उवाच तथैवास्तु शनेकं वै रक्षो भुवनसंस्थितः भक्तकामान् पूरयिष्ये त्वं ममैकं वच श्रृणु त्वत्कृतं मत्परं स्तोत्रं यः पटे शृणु द्वादशाष्टमजन्मस्तात् मास्तु तस्य वै क्षणिर्नर देवं ततेति प्रत्युवाचः ततः परमसन्तुष्टो जयेति मुनयो वदन् श्रीकृष्ण उवाच इदं शनैश्चरस्यात नृसिंहदेव संवादमेतस्तवनञ्च मानवः शृणोति य च भक्त्या सर्वाण्यभीष्टानि च विन्दते ध्रुवम् इति श्रीभविष्योत्रपुराणे श्रीशनैश्चरकृतश्रीनृसिंहस्तुति श्री सम्पूर्णम् श्रीगुरुभ्यो न Maha am <-hari -woon>